श्री म्री क्ली ग्लौ गंग गणपतए नम वरभरदार्वजनम वनय स्वाह ओं श्री श्रीमात्रेय नम शिवशक्क्यू नोम नम शिवाय ऊम वो वो श्रीगुरभ्यो नम मुगिजल वेणुगोपालदत्तात्रेय स्वामी ने नम ओं श्रॉ हम शाम मई ओम श्रां धूम त्रम गन्मो नम शिवाय वेणुदत्तात्रत्रत्रत्रत्रत्रत्रत्रत्रत्रे मोम मई द्रौ ग्रूँ श्री वेणुदत्तलदेव नम ओम गृम राम रेम राम विम जगदये नमः कमला वाला श्री मेरु चक्रमा नमः ओम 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 श्री राजराजेश्वरी देवी ओम श्री मात्रे नमः श्री राजनी स्तोत्रम विश्वेश्वरी निगिल्देव महर्षि पूज्य सिंहासना नयना भुज गोपवीता शंका बुझतामृत कुंभक पंच राजी सदा भगवती प्रसन्ना जन्मा प्रदहनी दव अग्निभूता तत्पादपङ्कजरतो गतचेतसां श्रेयोवतां सुकृतिनां भवपादभेत्री राज्ञी सदा भगवती भवतु प्रसन्ना देव्या ययादनुजरा च दुष्टचेतो न्यग्भावितं चरणनुपुरसितेन इन्द्रादिदेव हृदयं प्रविघासयन्ती राजी सदा भगवती भवतु प्रसन्ना दुखान्नवे ही पतितम् चरणागतम् जा सो दक्षसा नयति धाम परम दयाब्धि विष्णु गजेन्द्रमिव भीत भयापहत्री सदा भगवते भवतु प्रसन्ना यस्या विचित्रमखिलं हि जगत् प्रपंचम्

अजनिनाश वरं राज्ञी सदा भगवती भवतु प्रसन्ना यत्पादपङ्कज रजांसि मनोमलानि सम्मार्जयन्ति शिवविष्णुविरिञ्चिदेवै मृग्यान्यपश्चवं पश्चिमतनोः प्रणुतानि माता राज्ञ सदा भगवती भवतु प्रसन्न यदर्शन मृत नदी महदोभयुक्ता संप्लावयच्चकिल कृष्णाहरा सुकृतीनां भवता पहत्री, राज्ञी सदा भगवती भवतु प्रसन्न तत्पादचिंतन दिवाकर रश्मिमाला शांतर्बहिष्करण वर्ग

मूलाश्रया तडिदिवादिवाधिरन्ध्रमीढ्या मध्यस्थिता सकलनाडिसमोहपूर्णा राज्ञी सदा भगवती भवतु प्रसन्ना चैतन्यपूरित समस्तजगद्विचित्र मातृप्रमेय परिमाणतया च कास्ति या पूर्णवृत्त्यहमिति स्वपदादिरूढा

सन्दृश्यते निखिल वे जगतापि शश्वत् स्वान्तद्धृता परम परप्रमातृपदं विशन्ति राज्ञी सदा भगवती भवतु प्रसन्ना यानु यानुत्तरात्मनि पदे परमाब्धौ स्वातन्त्र्यशक्तिलहरीव बहिः सरन्ति अंलीयते स्वरसतः स्वपदे स्वभावा राजी सदा भगवती भवतु प्रसन्ना मेरो सदैव ही नरीशु विचित्रवाग्भिर्गायन्ति या भगवतीं परिवादिनीभिः विद्याधरा हि कुलकांकित विग्रहा सा राज्ञी सदा भगवती भवतु प्रसन्ना राज्ञी सदा भगवती मनसा स्मरामि सदा भगवती वचसा गृणामि सदा भगवती सरसा नमा राजी सदा भगवती शरण प्रपज्ये राजा स्त्रोत्रदु्यम पटे भक्तिमा नर नि दिव्या प्रसादन शिवसा युज्ञमा श्री विद्याधर विरचित हे राजी स्त्रोत्र ओ श्रीराजराजेश्वरी देव्यै नमः श्रीराजराजेश्वरी देव्यै नमः श्रीराजराजेश्वरी मन्त्रमातृकास्तव कल्याणायुतपूर्णचन्द्रवदनां प्राणेश्वरानन्दिनीं पूर्णां पूर्णतरं परे समहिषे पूर्णामृतात्मादिनीम् म्पूर्णां परमोत्तमामृतकलां विद्यावते भारते ते चक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरे एका राजि सवस्तवर्णविदाकारैकचिद्रूपिणी चैतन्यात्मकचक्रराजनिलयां चन्द्रान्तसञ्चारिणे भावाभावविभाविनीं भव परां सद्भक्तिचिन्तामणिं श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् ईहाधिक्परयोगवृन्दविनुतां स्वानन्दभूतां परां पश्यन्तीं तनुमध्यमां विलसिनीं श्रीवैखरीरूपिणीम् आत्मानात्मविचारिणीं विवरगाम्

श्रीचक्रप्रियबिन्दुदर्पणपरां श्रीराजराजेश्वरीं श्रीं बीजागतनादबिन्दुभरितामो ओङ्कारनादात्मिकां ब्रह्मानन्दघनोधरें गुणवतीं ज्ञानेश्वरीं ज्ञानदां इच्छाज्ञाकृतिनीं महीं गमगतवतीं गन्धर्वसंसेवितां श्रीचक्रप्रियबिन्दुदर्पणपरां श्रीराजराजेश्वरीम्

संयोग प्रिय रूपिणी प्रियवती प्रीता प्रतापोन्नता सर्वागतिशालिनी शिवतनो संदीपिनी दीपिनी श्रीचक्र प्रिय बिंदु तर्पण परां श्रीराज राजेश्वरी कर्म कर्म विवर्जिता कुलवती कर्म प्रदा कौलिनी कारुण्यां भुति सर्व पञ्च ब्रह्मसनातरासनगतां गेयां सुयोगान्वितां रे चक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् अस्युत्कुम्भनिव सनद्विति दियतः पीनोन्नता दाननता दानताम् हीलोन्पीनोन्नता दानताम् आराध्याभरणां सुरेन्द्रविनुतां शृङ्गारपीठालयाम् योन्याकारकयोनिमुद्रितकरां नित्यां सवार्णात्मिकनवार्णात्मिकां श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं लक्ष्मीलक्ष्मणपूर्णभक्तवरदां लीलाविनोदस्थितां लाक्षारञ्जितपादपद्मयुगलां ब्रह्मेन्द्र संसेवितां लोकालोकितलोककामजननीं लोकाश्रयाङ्कस्थिताम् श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीं ऋंकाराश्रितशङ्करप्रियतरुं श्री श्रीयोगपीठेश्वरीं माङ्गल्यायुतपङ्कजाभनयनां माङ्गल्यसिद्धिप्रदां कारुण्येन विशेषिताङ्ग श्रीचक्रप्रियबिन्दुतर्पणपरां श्रीराजराजेश्वरीम् सर्वज्ञान कलावतीं सकरुणां सर्वेश्वरीम सर्वगां सत्यां सर्वमयीं सहस्रदलजां तत्पन्नमोपस्थितां अंगा संग विवज्जितां सुखकरीं बालार्क कोटि प्रभां एकचक्र प्रिय बिंदु तर्पण

गोत्री गर्व निगर्विता गगन गंगा गणेश प्रिया श्रीचक्र प्रिय बिंदु तर्पण परा श्रीराज राजेशय रूपिणी समयिनी हंसारिणी हंसिनी वामाजार परायिनी सुकलजा सुकुलजा बीजावती मुद्रिणी कामाक्षी करुणार्द चिता ह्री श्री श्रीमूचंबि श्रीचक्रप्रिय श्री राज राजेश्वरी या विद्या जननी या वै जगन्मोहिनी ब्रह्मादिपीलिंद जगना, जगना, जगना संदायिनी या पंच प्रणवदीरे या मालिनी सापायात परदेवता भगवती री राजराजेश्वरी इतिश्री राजराजेश्वरी मंत्र मात्र संपूर्ण लोका समस्ता सुखिनो भवंतु लोका समस्ता सुखिनो भवंतु लोका समस्ता सुखिनो भवंतु ओम शांति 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 हे स्वस्थि यी राजराजेश्वरी మాతృకా స్థవాన్ని రాజ్ఞి స్తోత్రాన్ని వింటూ ఉన్నట్టయితే ఆయురారోగ్య ఐశ్వర్యాభివృద్ధి కలిగి ఆనంద జీవితం కలుగుతుంది శుభంభూయా